धीमहि ॐ वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। त्रैलोक्यमोहनाय धीमहि सीतारामाय नमः। वस्त्रम् इन्द्रायेन्द्रम् परीतानग्रम् दक्षाया सादरम् ईसानाविसंवेदे मोचम् तपस्सरन्नसाः इन्द्राय वस्यावस्यारेन्तस्तमामः। लक्ष्यं नमस्कार। लक्ष्मीकान्तं कमलनयोज्ञानकं विष्णुपञ्चदेवताय नमः। ओम यजमानस्वामिनं नमस्कारान् ध्यायामि। जाने पूजामि वाचस्पतये नमः। पुरं पूजामि विश्वरूपाय नमः। जंगम विश्वप्रियाय नमः। नामं पूजामि परमात्मने नमः। हृदय पूजामि श्रीकण्ठाय नमः। दन्तान् पूजामि सीतापतये नमः। तदा पूजामि ज्ञानकम्याय नमः। साहस्राय नमः। ओ कौसल्याय नमः। ओ कर्णौसरे नमः। वीरावरतिताय नमः। ओ चक्रोधाय नमः। जराचित्राय नमः। जगदर्गवे नमः। रक्षासंकरवे नमः। चन्द्रगणसहस्रयाय नमः। ओम ससंहृतस्मै नमः। ओम महादेवाय नमः। ओम महाविजाय नमः। ओम सर्वदेवसत्याय नमः। सीताय नमः। हरिये नमः। श्यामांगाय नमः। सुंदराय नमः। सूराय नमः। लीलावासनाय नमः। निरंतराय नमः। पराकाशाय नमः। ओम आत्माय नमः। ओम हरेशाय नमः। ओम परेशाय नमः। ओम वारकाय नमः। सर्वदेवात्मिकाय नमः। श्री नमः। पितृमूर्तये नमः। गगाय नमः। कृष्णे नमः। गणस्तमते नमः। सुवर्णदृश्य सदृश्याय नमः। हिरण्यरेशय नमः। दिवाकराय नमः। देवत्राय नमः। शङ्काय नमः। मंडले नमः। मृत्यवे नमः। पिंगलाय नमः। सर्वतापापनाय नमः। कवये नमः। विश्वाय नमः। महताय नमः। अभिक्ताय नमः। प्रमदाय नमः। ब्रह्मे नमः। ज्ञानरूपण्ये नमः। महेत्ये नमः। महेश नमः। वीतामानसाय नमः। वास्तव्ये नमः। वरदाय नमः। सर्वाभिवासोकस्मिन् पीतावासश्रोमानस्यानकायामध्ये।